सन्तु नः जलदश्यामाः सार्ङ्गज्याघातकर्कशाः त्रैलोक्यनगरस्तम्भाः चत्वारो हरिबाहवः। काव्यप्रकाशस्य द्वितीयोल्लासस्य व्याख्यानं प्रारब्धं। तत्र विलोकितं यत् शब्दः त्रिविधः भवति, वाचकः, लक्षकः, व्यञ्जकश्च। अर्थोऽपि त्रिविधः भवति। अभिहितान्वयवादिनां मतम् उपस्थापितं। येषां मते वाक्यार्थरूपः तात्पर्यार्थोऽपि भवति। एतदपि प्रतिपादितं यद् एतेषां मते पदानि अभिधया स्वकीयं स्वकीयं अर्थम् उपस्थापयन्ति। तदनन्तरम् अभिधा व्यापारस्य विरामः भवति। तत्पश्चात् पदार्थाः आकांक्षा योग्यता सन्निधिवशात् वाक्यार्थं प्रतिपादयन्ति। अतएव माणिक्यचन्द्रस्य संकेतटीकायाम् इदं पद्यम् उद्धृतं वर्तते। पदानि स्वं स्वमर्थमुक्त्वा निवृत्तव्यापाराणि अथेदानीम् अर्थोऽवगतः अर्थान्तरं बोधयति। पदस्य वृत्त्यायभिधया उपस्थापिताः अर्थाः आकांक्षादिवशेन वाक्यार्थं प्रतिपादयन्ति। एवं अत्र पदवृत्तिः अभिधा उच्यते। अर्थात् पदनिष्ठं पदार्थोपस्थापकत्वं पदार्थोपस्थितिजनकत्वं वा यदस्ति तदेव अभिधा वर्तते। अनया अभिधया अभिहितानाम् उपस्थापितानां पदार्थानाम् अन्वयम् आकांक्षादिवशात् ये स्वीकुर्वन्ति ते अभिहितान्वयवादिनः सन्ति। तत्र यद्यपि पदार्थाः एव वाक्यार्थं प्रतिपादयन्ति, वाक्यार्थस्य शब्दवृत्तेः अविषयत्वे शाब्दबोधे भानं न भवेत्। एवं च वाक्यार्थस्य अन्यलभ्यता स्यात्। अतः वाक्ये एका वृत्तिः कल्प्यते, यस्याः नाम तात्पर्यवृत्तिः अस्ति। वाक्यनिष्ठम् अन्वयबोधकत्वम् अन्वयानुभावकत्वं वा यद् वर्तते तदेव तात्पर्यम् अस्ति। उक्तम् अन्यत्र वर्तते यत् तात्पर्यं वक्तुः अभिप्रायविशेषः वक्तुः इच्छा तात्पर्यं भवति। इच्छारूपं तात्पर्यं लौकिकेषु वाक्येषु संभवति, किन्तु अपौरुषेये वाक्ये न संभवति। अतः अभिहितान्वयवादिनां मते वाक्यनिष्ठं
यद अन्वय बोधकत्वं वर्तते तदेव तात्पर्यम् इति स्वीकरणीयम्। अत्र तात्पर्यवृत्तेः अर्थात वाक्यनिष्ठा या अन्वयबोधकता रूपा वृत्तिः अस्ति तस्याः सहायकाः भवन्ति आकांक्षादयः पौर्वापर्यादि रूपा आकांक्षा प्रकृतिः पूर्वं भवति प्रत्ययः पश्चात् भवति। एवं अन्वय विरोधिनः ज्ञानस्य अभावः योग्यता वर्तते। एवं ययोः पदार्थयोः अन्वयः भवति तत्र कश्चित् अनुयोगी भवति कश्चित् प्रतियोगी च भवति। अतः अन्वय प्रतियोग्यनुयोगिनोः अव्यवधानेन उपस्थितिः तत्र आसक्तिः उक्ता। एतद्विषये पूर्वमपि बहु कथितम्। एवं तात्पर्यार्थः अपि भवति। वाक्यनिष्ठाया वर्तते अन्वय बोधकत्वरूपा अन्वयानुभावकत्वरूपा वा या वृत्तिः तस्याः विषयः अर्थः वाक्यार्थः उच्यते। वाक्यार्थेपि वाच्यत्वस्य व्यवहारः भवति। यद्यपि अस्मिन् मते अभिधा बोध्ये एव अभिधया एव उपस्थाप्ये अर्थे पदार्थे वाच्य व्यवहारः, किंतु वाच्य व्यवहारः तात्पर्यार्थेपि भवति। अतः वाक्यार्थ रूपः यः वाच्यार्थः तस्यापि व्यंजकता अग्रे या प्रतिपादिता सा संगच्छते। यदा कश्चित् भाषान्तरं शिक्षते या भाषा व्यवहारे नास्ति तदा कश्चित् पदानाम् अर्थं कोशादिभिः जानाति। तदनन्तरं पदार्थं ज्ञात्वा पदार्थज्ञानद्वारा वाक्यार्थं जानाति। शक्तिग्राहकः व्याकरणरूपः शास्त्रविशेषः यः वर्तते व्याकरणं वर्तते। अत्र पदपदार्थद्वारा एव वाक्यवाक्यार्थं प्रति यात्रा मानसी भवति। अतः अभिहितान्वयवादः स्वीकृतः अस्ति। भाषान्तरस्य ज्ञानं तत्रापि तस्याः भाषायाः ज्ञानं या व्यवहारे नास्ति। केवलं कोशं दृष्ट्वा व्याकरणादि अधीत्य या भाषा ज्ञायते तत्र पूर्वं पदपदार्थज्ञानं भवति। अतः पदपदार्थज्ञानम् अपेक्ष्य अभिहितान्वयवादः अपि स्वीकरणीयः भवति। पुनः अग्रे अन्विताभिधानवादस्य मतं प्रतिपादितं मम्मटेन उक्तं वाच्य एव वाक्यार्थः इत्यन्विताभिधानवादिनः। अन्वितस्यैव अर्थस्य अभिधानम् अभिधा विषयत्वं ये बोधयन्ति ये वदन्ति
ते प्रभाकर मतानुयायिनः अन्विताभिधानवादिनः सन्ति। एतेषां मते शक्तिग्राहक शिरोमणिः वर्तते व्यवहारः। पूर्वं बालः व्यवहारेणैव भाषां शिक्षते। उत्तमवृद्धः यदा गामानय इति वदति तदनन्तरं बालः गवानयनप्रवृत्तं मध्यमवृद्धं पश्यति। एवं आनीयमानं गोपदार्थं स बालकः विलोकते। तस्य गोपदस्य शक्तिग्रहः संकेतग्रहः आनयनक्रियान्विते एव गोपदार्थे भवति। एवं आनय इति पदस्य शक्तिग्रहः गवान्विते एव आनयने भवति। इत्थं शक्तिग्रहस्य विषयः व्यवहारदृशा केवलः पदार्थः न भवति, अपितु क्रियया या क्रियाविशेषेण अन्वितः एव कश्चन पदार्थः कारकपदार्थः भवति, अथवा क्रिया कारकपदार्थेन अन्वितः कश्चन क्रियाविशेषरूपः अर्थः भवति। शक्ति एवं शक्तिग्रहस्य विषयः अन्वितः एव पदार्थः भवति, किन्तु पश्चात् पदस्यापि शक्तिः तत्र कल्प्यते, तत्रापि अन्विते एव वस्तुतः। यदा बालकः द्वित्राणि वाक्यानि शृणोति कि गाम आनय, गाम बधान, गाम धोक्षि, तर्हि यदा स अनेकाः क्रियाः शृणोति तदा क्रिया सामान्येन अन्विते गोपदार्थे गोपदस्य शक्तिं स स्वीकरोति। इत्थम् अन्विताभिधानवादे क्रिया सामान्येन अन्विते कारकपदार्थे गवादिकारकपदानां शक्तिः निर्धार्यते। एवमेव गाम आनय, अश्वम आनय, दुग्धम आनय इत्यादीनि वाक्यानि यदा बालः शृणोति तदा पर्यन्ते निश्चिनोति यत् आनयपदस्य शक्तिः केवले दुग्धानयने नास्ति, केवले गवानयने नास्ति, केवले अश्वानयने नास्ति, अपितु कारकसामान्येन अन्विते आनयने आनयपदस्य शक्तिः वर्तते। एवं प्रत्ययपदस्य अम टा इत्यादि प्रत्ययपदस्य शक्तिः प्रत्ययार्थसामान्येन अन्विते प्रत्ययविशेषार्थे निर्णीयते। अम पदस्य शक्तिः प्रकृत्यर्थसामान्येन अन्विते कर्मत्वे निर्णीयते। अतएव गाम, अश्वम, दुग्धम इत्यत्र प्रकृतयः भिन्नाः भवन्ति, प्रकृत्यर्थाः भिन्नाः सन्ति, किन्तु रूपः अर्थः अम विभक्त्या प्रतीयते। अतः अमः शक्तिग्रहः प्रकृत्यर्थसामान्य
सामान्यान्विते कर्मत्वे भवति। एवमेव प्रकृतिपदस्य शक्तिग्रहः कारकसामान्यान्विते कारकविशेषे भवति। यथा गां, गवा, गवे, गोः, गवी इत्यादि यदा उच्यते तर्हि अत्र गोपदार्थस्य शक्तिग्रहः तत्र प्रत्यार्थसामान्यान्विते अमादि प्रत्यार्थसामान्यान्विते तत्र गवी गोपदार्थस्य शक्तिग्रहः भवति। इत्थं तत्र अन्विताभिधानवादे पर्यन्ते सामान्येन अन्वितः विशेषरूपः यः पदार्थः तत्रैव शक्तिग्रहः निश्चीयते, किन्तु प्रारम्भः विशेषेणान्विते विशेषे भवति। यथा पूर्वम् एकं वाक्यं श्रुतं गाम् आनय, अत्र तु आनयनक्रिया अपि विशेष्यभूता एवं गोपदार्थः अपि विशेष्यः। प्रथमवाक्यं यदा श्रुतं बालेन तदा तत्र तेन आनयनान्विते एव आनयनक्रिया विशेषान्विते एव गोरूप विशेष पदार्थे गोशब्दस्य शक्तिग्रहः कृतः। एवं आनय इति पदार्थस्य शक्तिग्रहः गो पदार्थ विशेषान्विते आनयन क्रिया विशेषे एव शक्तिग्रहः स्वीकृतः। तत्र तु प्रारंभे उभयांशः विशेषरूपः अपि भवति। अतः सर्वप्रथमम् अन्वित विशेषे एव शक्तिग्रहः जायते, पश्चात् तु सामान्य विशेष रूपे पदार्थे शक्तिग्रहः पर्यवस्यति इति अन्विताभिधानवादिनां मतं वर्तते। ते कथयन्ति तत्र उपजीव्या या वर्तते शक्तिबुद्धिः शक्तिग्रहः अन्विते एव भवति। अतः उपजीव्यभूतः यः शक्तिग्रहः तस्य विषयता अन्विते एव पदार्थे भवति। अतः अन्वितः एव पदार्थः पदशक्त्या अभिधेयः भवति। अतः वाक्यार्थः यः वर्तते स अभिधा विषयत्वेन स वाच्य एव भवति। इत्थं वाक्ये शक्य बुद्धिजनकत्वं यत् वर्तते, शक्यार्थानुभावकत्वं यत् वर्तते तदेव अभिधा अस्ति। तत्र टीकाकारैः उक्तं विशेषतः तत्र विवरणकारेण प्रतिपादितम् अस्ति यत् अयं विशेषरूपः यः वाक्यार्थः अस्ति स वाच्य एव वर्तते। शक्य बुद्धि विषयत्वम् एव वाच्यत्वं वर्तते। तद्बुद्धि जनकता एव वाचकता अस्ति, सा एव शक्तिः अस्ति। तत्र विवरणकारेण प्रतिपाद्यते एषा या शक्यता वर्तते सा वस्तुतः ज्ञाननिष्ठा वर्तते। बुद्धिः एव तत्र शक्या वर्तते, किन्तु तस्याः बुद्धेः विषयः पदार्थः भवति। अतः पदार्थेषु अपि शक्यतायाः आरोपः भवति।
अतः पदार्थाः ये सन्ति अर्थात वाक्यार्थाः ये सन्ति अन्विताः पदार्थाः ये सन्ति अन्वितः पदार्थः वाक्यार्थः यः वर्तते तत्रापि शक्यस्य वाच्यस्य व्यवहारः भवति तत्र शक्यता वाच्यता च आरोपिता वर्तते वस्तुतः बुद्धिः एव शक्या वर्तते एवं तत्र गोपदजन्या अथवा आनयनपदजन्या या बुद्धि वर्तते तस्याः बुद्धेः विषयः पदार्थोऽपि भवति एवं च अन्वितः यः पदार्थः अर्थात अन्वयः यः वर्तते सोऽपि भवति तदेव उक्तं ज्ञाननिष्ठा एव शक्यता तद विषयेषु उपचर्यते इति। एवं प्रकारेण वाक्यस्य पदानां वा कार्यांशे व्यक्तिरूपे वा अंशे शक्ति गृहीता भवति वाच्यता अस्ति प्रथमा व्युत्पत्तिः अन्विते एव पदार्थे भवति तस्मात् कारणात् अन्वितानाम् एव अभिधानम् अत्र स्वीक्रियते। इत्थम् अन्विताभिधानवादे यथा मम्मटेन पंचमोल्लासे प्रतिपादितं यत् पर्यवसितदृष्ट्या यदि वयं विलोकयामः तर्हि पश्यामः यत् सामान्यान्वितः पदार्थः अत्र शक्तिग्रहस्य विषयः भवति। एवं अन्विताभिधानवादे वस्तुतः वाच्यता सामान्यान्वित विशेषे भवति अर्थात गोपदस्य वाच्यता या वर्तते सा क्रिया सामान्येन अन्विते गवि वर्तते। एवं आनय शब्दस्य या वाच्यता वर्तते सा यत्किंचित् कारक पदार्थान्विते आनयने वर्तते। एवं आनयनम् अत्र विशेषः कारक पदार्थः तत्र सामान्यभूतः। एवं क्रियापदानां कारकपदानां प्रकृतिपदानां प्रत्ययपदानां वा सर्वत्र अन्वित सामान्यान्विते सामान्येनैव अन्विते विशेषे शक्तिग्रहः भवति। अतः अभिधायाः विषयः तत्र सामान्यान्वित विशेषः भवति किन्तु वाक्यार्थः यः भवति असौ अतिविशेषरूपः भवति। अतः स तात्पर्यवृत्तेः स्वीकारं विना न ज्ञातुं शक्यते। यथा गामानय केनचित् उक्तं तर्हि अत्र गोरूपः अंशः अपि विशेषरूपः आनयन क्रियारूपः अंशः अपि विशेषरूपः तर्हि गवानयने अथवा आनयन क्रिया विशिष्टे गवि न अत्र आनयपदस्य शक्तिः गृहीता नापि च गोपदस्य शक्तिः पर्यवसित रूपेण गृहीता भवति। अस्मात् कारणात् अन्वित विशेषः अतिविशेष रूपः यः भवति वाक्यार्थः असौ अन्विताभिधानवादेपि अवाच्यः एव भवति। अभिधायाः विषयः स न भवति। अतः अन्वित विशेष बोधनार्थम अन्वित विशेष बोधकत्व रूपा तात्पर्य वृत्ति ही वाक्ये अवश्यमेव स्वीकरणीया इति ज्ञापयितुम् अथवा इति ध्वनितुम् वाच्य एव वाक्यार्थ अन्विताभिधानवादिनः
तो अन्विता अत्र कृतः। अनेन मम्मटस्य अत्र अरुचिः प्रतीयते। अरुचेः बीजं पंचमोल्लासे व्यञ्जनायाः प्रतिष्ठापनस्य प्रसंगे स्वयमेव तत्र मम्मटेन प्रतिपादितम् उक्तं च यत् यभिहितान्वयवादे वाच्यः अभिधायाः विषयः सामान्य पदार्थः भवति, पदार्थ सामान्यं वा भवति, तन्मतेपि वाक्यार्थः तात्पर्यार्थः अभिधा विषयः नास्ति। अतः मुख्य रूपेण तत्र वाक्यार्थे वाच्यत्वस्य व्यवहारः कर्तुं न शक्यते। एवं अन्विताभिधानवादेपि सामान्यावच्छादितः विशेषरूपः एव पदार्थः शक्तिग्रहस्य विषयः भवति। अतः सामान्यान्वित एव विशेषे वाच्यता संभवति। अतिविशेषरूपः यः वाक्यार्थः तत्र वाच्यता न संभवति। इत्थम् अन्विताभिधानवादिनः इत्यत्र एकवचनेन सूचितम् इति काव्यप्रकाशस्य टीकाकाराः प्रतिपादयन्ति। इत्थं वस्तुतः यदि विचार्यते तर्हि अस्माकं शाब्दीयात्रा कदाचित् वाक्यात् प्रारभते, कदाचित् च व्याकरणादिभिः पदात् प्रारभते। अतः एकया दृष्ट्या अभिहितान्वयवादोऽपि समीचीनः, अन्विताभिधानवादोऽपि समीचीनः। अतः तयोः समुच्चयः, तयोः संग्रहः क्रियते तृतीयेन मतेन। किन्तु येषाम् अखण्डवाक्यवाक्यार्थवादिनां वैयाकरणानां मतं वर्तते, तन्मते तु अखण्डवाक्यवाक्यार्थवादे न अभिहितान्वयवादः संभवति, न अन्विताभिधानवादः इति चतुर्थं मतं वर्तते। मम्मटेन यत्र प्रकृतिव्यञ्जकता, प्रत्ययव्यञ्जकता, पदव्यञ्जकता, वाक्यव्यञ्जकता, पदार्थव्यञ्जकता, वाक्यार्थव्यञ्जकता च प्रतिपादनीया अस्ति। अतएव अत्र अभिहितान्वयवादस्य अन्विताभिधानवादस्य च मतं प्रतिपादितं वर्तते। परमार्थदशायां यथा ब्रह्मणि सर्वस्य लयः, तथैव यदा पदपदार्थकल्पना न क्रियते तदा तु न भवतु पदपदार्थविभागः, न भवतु वृत्तिविभागः इत्यन्यत् इति पंचमे स्वयमेव वक्ष्यति मम्मटः। एवं शब्दविभागः शब्दार्थविभागश्च अत्र प्रदर्शितः। एतदग्रे तत्र उच्यते सर्वेषां प्रायशोऽर्थानां व्यञ्जकत्वम् अपिष्यते। अत्र यत् सूत्रम् अस्ति तत्र सर्वेषां प्रायशः अर्थानां व्यञ्जकत्वम् अपि इष्यते। अत्र अपि शब्दस्य प्रयोगः व्यञ्जकत्वम् इत्यनन्तरम् अस्ति। अतः केषाञ्चित् मते असङ्गति भवति कि अर्थानां व्यञ्जकत्वम् अपि भवति तो किं तर्हि अर्थेषु वाचकत्वम् अपि भवति, अर्थः वाचकः न भवति। अतः
अपि शब्दस्य समन्वयः अर्थानाम् इति पदानन्तरं कर्तव्यः। भिन्नक्रमत्वेन अपि शब्दः अत्र योजनीयः। तेन अर्थानाम् अपि व्यञ्जकत्वं भवति। अपि शब्देन शब्दानामपि तत्र ग्रहणं भवति। तेन शब्दाः अपि व्यञ्जकाः भवन्ति। शब्देषु अपि व्यञ्जकत्वं भवति, व्यञ्जनाव्यापारः भवति। एवं अत्र साहित्यशास्त्रे अर्थेपि व्यञ्जकत्वं भवति इति अर्थः सम्पद्यते। अत्र पुनः संशयः भवति, प्रायशः इति कथनस्य किं रहस्यं? तर्हि टीकाकारैः प्रतिपादितं यत् अर्थः त्रिविधः भवति। वाच्यः, लक्ष्यः, व्यङ्ग्यः। तत्र वाच्योऽपि व्यञ्जकः भवति, लक्ष्योऽपि व्यञ्जकः भवति, एवं व्यङ्ग्यार्थः अपि व्यञ्जकः भवति। तत्र व्यङ्ग्यार्थः त्रिधा भवति: वस्तुरूपः, अलङ्काररूपः, रसरूपश्च। विधिरूपः, निषेधरूपः, विधिनिषेधो भयभिन्नरूपः वा योऽर्थः व्यज्यते सोऽर्थः वस्तु कथ्यते। अलङ्काररूपत्वेन व्यज्यमानः अर्थः अलङ्कारः उच्यते। स यद्यपि अलङ्करणीयः भवति, किन्तु ब्राह्मणश्रमणन्यायेन सोऽलङ्कारः उच्यते। व्यज्यमाने अलङ्कारे अलङ्करणीयत्वं भवति, न तु सौन्दर्यसाधनत्वम् अथवा अलङ्कारत्वं भवति। किन्तु वाच्यदशायां यः उपमादिः अलङ्कारः कदाचित् अलङ्कारत्वम् अनुभवति, व्यङ्ग्यदशायां यद्यपि तत्र अलङ्कारत्वं न भवति, किन्तु भूतपूर्वम् अलङ्कारत्वम् आदाय अलङ्कारशब्देनैव स व्यङ्ग्यः उपमादिः अलङ्कारः व्यवह्रियते इति। अलङ्कार्यशब्देन व्यवहारः न भवति, यद्यपि तत्र अलङ्कार्यत्वम् अस्ति। यथा कश्चन ब्राह्मणः यदा श्रमणः सम्पद्यते तदानीं श्रमणावस्थायां तत्र ब्राह्मणत्वं न सम्भवति। तथापि अन्येभ्यः श्रमणेभ्यः भेदं ख्यापयितुं तत्र ब्राह्मणश्रमण इति व्यवहारः भवति। तथैव अत्रापि ज्ञेयः। एवं व्यङ्ग्यार्थः वस्तुरूपः, अलङ्काररूपः एवं च रसरूपः। तो रसरूपः यः व्यङ्ग्यार्थः स व्यङ्ग्य एव भवति, तत्र व्यञ्जकता न भवति। तो रसरूपे व्यङ्ग्यार्थे व्यञ्जकत्वस्य अभावः प्रायशः इति पदेन सूच्यते। प्रायः समे अर्थाः व्यञ्जकाः भवन्ति, किन्तु रसरूपः व्यङ्ग्यार्थः व्यञ्जकः न भवति। किञ्च वस्तुरूपोऽपि अर्थः तदैव व्यञ्जकः भवति यदि तत्र वक्त्रादीनां वैशिष्ट्यस्य ज्ञानं भवति। अयम् अर्थः केन वक्त्रा प्रतिपाद्यते, कस्मिन् प्रसंगे प्रतिपाद्यते, कं प्रति प्रतिपाद्यते इति यावत् न निश्चीयते तावत् तत्र व्यङ्ग्ये
वस्तुन्यपि व्यंजकत्वं न भवति। अतः प्रायशः इति पदं प्रयुक्तम्। एवं सर्वेषां प्रायशोऽर्थानां व्यंजकत्वमपि उच्यते इति यत् सूत्रम् अस्ति तस्य अर्थः जातः यत् सर्वे अर्थाः वक्त्रादि वैशिष्ट्येन पुरस्कृताः सन्तः वक्त्रादि वैशिष्ट्यसाहाय्येन सर्वेपि अर्थाः रसभिन्नाः सर्वेपि अर्थाः व्यंजकाः भवन्ति। रसभिन्नाः वक्त्रादि वैशिष्ट्यसहायाः सर्वेपि अर्थाः व्यंजकाः भवन्ति। एवं अपि शब्देन शब्दास्तु व्यंजकाः भवन्त्येव। एतत् यत् सूत्रं वर्तते तत्र शंका भवति यत् पूर्वं काव्यलक्षणे शब्दशब्दस्य उपादानं कृतं, पुनश्च शब्दस्यैव विभागः पूर्वं दर्शितः, तदनन्तरम् अर्थस्य प्रसङ्गः भवति। तर्हि पूर्वं शब्दानां व्यंजकत्वं वक्तव्यम् आसीत्, किन्तु मम्मटेन शब्दानां व्यंजकत्वं पूर्वं न प्रतिपादितम्। अर्थानामेव व्यंजकत्वं पूर्वं किमर्थं प्रतिपाद्यते इति जायते जिज्ञासा। अस्याः समाधानं वर्तते यत् शब्देषु व्यंजकत्वं व्याकरणशास्त्रदृष्ट्या दृष्टं। तत्र स्फोटव्यंजकाः वर्णाः सन्ति। तेषु वर्णेषु वर्णरूपेषु शब्देषु व्यंजकत्वं तु वैयाकरणैः स्वीकृतम्। अतः शब्दगतं व्यंजकत्वं क्वचित् दृष्टम् अस्ति, किन्तु अर्थगतं व्यंजकत्वं शास्त्रान्तरे दृष्टं नास्ति। अर्थे कैश्चित् लिंगत्वम् एव स्वीक्रियते अनुमितिवादिभिः, अनुमापकत्वम् एव अर्थेषु स्वीक्रियते, कैश्चित् अर्थेषु लक्षकत्वम् एव स्वीक्रियते। यथा मुकुलभट्टेन व्यङ्ग्यार्थस्य अंतर्भावः लक्ष्यार्थे एव कृतः, भाक्तवादिभिः अर्थेषु लक्षकत्वं स्वीकर्तुं शक्यते, व्यंजकत्वम् अर्थे दृष्टं नास्ति। अतः अर्थगतस्य अदृष्टस्य व्यंजकत्वस्य साधनाय अर्थानामेव व्यंजकत्वम् अत्र पूर्वं प्रतिपादितम् इति काव्यप्रकाशस्य मधुमती नामिका टीका तत्र लिखति। तस्याः पंक्तेः वर्तते शब्दव्यंजकत्वं स्फोटव्यंजकवर्णेष्वेव दृष्टम्, अर्थव्यंजकता तु न दृष्टा अस्ति इति असान्दृष्टिकत्वमाशंका मात्रम् अपनेतुम् इदम् उक्तम् इति। अतः अर्थ व्यंजकत्वं प्रतिपादितम्। पुनः माणिक्यचन्द्रस्य यः संकेतः वर्तते स कथयति यत् व्यंजकत्वम् अपिष्यते इति अपि शब्दः अत्रैव स्थापनीयः। अत्र अपि शब्देन उच्यते यत् अर्थेषु केवलं प्रत्ययत्वम् अर्थात् शब्दबोध्यत्वम् एव न भवति, अपितु व्यंजनया बोधकत्वम् अपि भवति। एवं अपि शब्देन अर्थेषु प्रत्ययत्वस्य अर्थात् ज्ञेयत्वस्य समुच्चयः वर्तते।
कि अर्थाः शब्देन प्रतिपाद्याः भवन्ति, एतेषु प्रतिपाद्यत्वम् अपि भवति, किंच येषु शब्देषु येषु अर्थेषु व्यंजकत्वम् अपि भवति। अतः अपि शब्दः यथास्थानं समीचीनः एव वर्तते। अर्थगतस्य प्रत्ययत्वस्य प्रतिपाद्यत्वस्य अत्र अपि न समुच्चयः विधेयः इति। वक्ते बोधव्यादि वैशिष्ट्यादेव अर्थे व्यंजकत्वं भवति, अतः प्रायशः इति पदम् उपात्तम्। इत्थम् अस्मिन् सूत्रे प्रयुक्तः यः वर्तते अपि शब्दः, तद्विषये एतादृशः विचाराः अत्र सन्ति। सर्वेषां प्रायसोऽर्थानां व्यंजकत्वम् अपिष्यते, सर्वेऽपि अर्थाः व्यंजकाः भवन्ति। रसभिन्नाः सर्वे अर्थाः वक्त्रादि वैशिष्ट्य साहाय्येन व्यंजकाः भवन्ति, प्रतिपाद्यास्तु एते रसा भवन्त्येव। इत्थं सूत्रेण अर्थगतं व्यंजकत्वम् आर्थी व्यंजना या वर्तते सा अत्र सूचिता वर्तते। अतः एवं अर्थगतं व्यंजकत्वं केवलं सूत्रेण सूचितं, तदेव उदाहरणद्वारा अत्र प्रतिपाद्यते। तत्र वाच्यस्य यथा, तो वाच्यस्य यथा व्यंजकत्वं भवति, सर्वे अर्थाः व्यंजकाः भवन्ति। तत्र प्रथमः वर्तते वाच्यः अर्थः। तो माये धरोव अरणम अज्जहुरर्थी ती साहियम तुमये इत्यादि प्राकृत गाथा वर्तते। अत्र संस्कृत छाया अस्ति। मातर्गृहोपकरणम् अद्य खलु नास्ति इति कथितं त्वया, तद्भन किं करणीयम्, एवमेव न वासरः स्थायी अथवा एवमेव न वासरः तिष्ठति। अत्र काचन पुत्रवधूः स्वश्वश्रूं कथयति कि हे मातः, गृहोपकरणं गृहस्य यानि उपकरणानि भवन्ति, शाकः, ईंधनं, जलादिः, तो शाकेन्धनपत्रजलादिरूपः गृहसंभारः गृहोपकरणम् अद्य नास्ति। गृहे न शाकः वर्तते, न ईंधनं वर्तते, न अदनीयाः भक्षणीयाः तण्डुलादयः सन्ति, जलमपि नास्ति इति खलु निश्चयेन त्वया एव प्रतिपादितं, न तु मया उच्यते। यदि मया एव उक्तं स्यात् तदा तु तत्र भवत्याः मिथ्यात्वस्यापि शंका भवितुम् अर्हति, किन्तु प्रमाणभूतया त्वया एव अद्य बोधितं कथितं यत् खलु निश्चयेन गृहस्य उपकरणं नास्ति इति। हे मातः, त्वया यत्र बोधितं तद् भण, तस्मात् कारणात् त्वं भण कथय किं करणीयं, मया अद्य किं करणीयम् इति शीघ्रं वक्तव्यम्, आज्ञा देया। यतो हि यः वासरः वर्तते, यद् दिनं वर्तते, तत् एवमेव न तिष्ठति। दिनम् अवसानोन्मुखं
भवति। अत्र यः वाच्यार्थः वर्तते, वाक्यार्थः अत्र यः वर्तते तदस्ति कि गृहोपकरणाभावः अत्र प्रामाणिकः वर्तते। त्वयैव प्रतिपादितत्वात् अतः गृहोपकरणाभावः नायिकया एवं कथनं किं करणीयम् इति प्रश्नः। तो एते ये वाक्यार्थाः सन्ति तैः वाक्यार्थः द्योत्यते यत् एषा या नायिका वर्तते स्वैरविहारार्थिनी वर्तते। स्वैरं स्वच्छन्दम् उपपतिना सह विहारम् अर्थयितुं शीलम् अस्ति अस्याः। एषा स्वच्छन्दं विहर्तुम् इच्छति इति बोधः सहृदयेषु जायते। नायिका निष्ठस्य स्वैरविहाराभिलाषस्य यः बोधः भवति, व्यञ्जनया यत्र यः स्वैरविहारः प्रतिपाद्यते तत्र प्रकरणस्य किंच वक्त्र्याः नायिकायाः वैशिष्ट्यात् भवति। यदि एवं काचित् सती स्त्री, पतिव्रता स्त्री स्वश्रुं पृच्छति तदा एवं व्यञ्जनया कथञ्चिदपि बोद्धुं न शक्यते यत् एषा स्वैरं विहारम् इच्छति। किन्तु नायिकायाः, वक्त्र्याः नायिकायाः चरित्रं पूर्वं दृष्टं। यदेषा असती वर्तते, पतिव्रता एषा नास्ति, तस्मात् कारणात् अत्र व्यङ्ग्यार्थः भवति, व्यञ्जनया बोद्धुं शक्यते। मन्ये इयं साकेन्धनादि व्याजेन उपपतिना सह रन्तुम् इच्छति। एवं नायिकायाः प्रकृतवचनरूपः ईदृशवचनरूपः अनुभावः अस्ति। अनेन स्वैरविहारे औत्सुक्यरूपः व्यभिचारी भावः यत्र व्यज्यते, अतः वैयञ्जनिकः शाब्दबोधः भवति। स्वैर विहारार्थिनी एषा, अर्थात स्वैर विहारौत्सुक्यवती एषा वर्तते नायिका। अन्ते च व्यज्यते परकामुक विषयः रत्याभासः, अर्थात नायिकायाः परकामुकं प्रति अनौचित्येन रतिः प्रतीयते। अतः अत्र वर्तते श्रृंगाररसाभासः। किंतु अत्र यः वर्तते वाक्यार्थः, स वाक्यार्थः अत्र वक्तृवैशिष्ट्येन अमुम् अर्थं व्यञ्जनया बोधयति। अत्र यः वाक्यार्थः न तु केवलः पदार्थः, वाक्यार्थः एव एतादृशस्य अर्थस्य व्यञ्जकः अस्ति। तत्र अन्विताविधानवादे वाक्यार्थस्तु वाच्यः मन्यते एव, अतः वाच्यस्य व्यञ्जकत्वम् अत्र निर्विवादं वर्तते। वाक्यार्थः हि वाच्यः एव भवति। यदि अभीतान्वयवादः यत्र स्वीक्रियते तर्हि वाक्यार्थस्तु वाच्यः नास्ति, किन्तु वाक्यार्थे तत्र वाच्यत्वम् आरोपितं स्वीकरणीयम्।
यतो हि पदार्थः यत्र वाच्यः वर्तते पदार्थनिष्ठं वाच्यत्वं वाक्यार्थे आरोप्य व्यवहारः भवति वाच्य इति। तत्र अभीतान्वयवादे पदार्थगतस्य वाच्यत्वस्य वाक्यार्थे आरोपस्य कारणं वर्तते व्यवहार एव। यतो हि वाक्यार्थेपि वाच्यपदेन व्यवहारः भवति। अतएव अलङ्काराणां वाच्यता स्वीक्रियते। अलङ्काराः ये भवन्ति ते वस्तुतः भवन्ति वाक्यार्थरूपाः अन्वयरूपाः। यथा उपमा सादृश्यरूपा भवति, चमत्कारी सादृश्यरूपा। रूपकालङ्कारः यः भवति स अभेदरूपः। चन्द्रस्य मुखे अभेदः तत्र वर्ण्यते। सादृश्यमूलकः तत्र अभेदः तत्र तादात्म्यं। सोऽपि अभेदः विशेष्यविशेषणभावरूपः सम्बन्धः एव भवति। एवं अलङ्काराः सम्बन्धरूपाः एव भवन्ति, वाक्यार्थरूपाः एव भवन्ति। अतएव तत्रापि वाच्यत्वस्य व्यवहारः अभिहितान्वयवादमतेन पदार्थगतं वाच्यत्वं वाक्यार्थे आरोपणीयम् इति टीकाकाराः वदन्ति। अतः यत्र वाक्यार्थस्य व्यञ्जकत्वेपि वाच्यस्य यथा इति कथनं न विरुद्धं। यतो हि गुरुमते तु वाक्यार्थे वाच्यत्वं स्वीकृतम् एव। अभिहितान्वयवादी मतेपि तत्र पदार्थगतं वाच्यत्वम् आरोप्य वाक्यार्थे वाच्यपदेन व्यवहारः कर्तव्यः। इत्थम् अत्र वाच्यार्थस्य व्यञ्जकता प्रतिपादिता वर्तते। पुनः अग्रे लक्ष्यस्य अर्थस्य व्यञ्जकता व्यङ्ग्यस्य अर्थस्य च व्यञ्जकता प्रतिपादिता अस्ति। एवं ज्ञातव्यं यत् वाक्यनिष्ठं पदसमूहरूपवाक्यनिष्ठं अन्वयानुभावकत्वं यदस्ति, अन्वयबोधकत्वं यदस्ति तदस्ति तात्पर्यम्। एतादृशतात्पर्यस्य स्वीकारे वैदिकवाक्यानामपि संग्रहः भवति। अन्विताभिधानवादे अन्वितानि पदानि एव तत्र अन्वितम् अर्थम् अभिदधति, अभिधया बोधयति। अतः तेषां मते वाक्यार्थः वाच्य एव वर्तते।